अभिवादये अहमस्मि लता। अत्र भवतां स्वागतम् एतस्मिन् डीडी न्यूज़ वार्ता प्रसारणे। अथ प्रमुखाः वार्ताः। लोकसभायां रात्रौ 1 यावत् प्रवर्तितं गतम् ऑपरेशन सिन्दूर इत्येतं विशिष्टाभियानमालक्ष्य चर्चा। अद्य मध्याह्ने 12 गृहमन्त्री अमितशाहः उपस्थापयेत् नैजं विचारम्। नेता विपक्षः राहुल गान्धी अथ अन्ये सांसदाः भवेयुः उपस्थिताः। तावत् प्रधानमन्त्री नरेन्द्र मोदी सायंकाले प्रकाशयेत् समापनभाषणम्। राज्यसभायामपि अद्य ऑपरेशन सिन्दूर इत्येतद् विशिष्टाभियानमालक्ष्य 16 होरात्मिकी चर्चा समारभेत। रक्षामन्त्री राजनाथ सिंहः कुर्यात् चर्चायाः समारम्भम्। विपक्षिपक्षतः मल्लिकार्जुन खड़गे इत्येषः भविष्यति प्रथमः वक्ता। विधेयकानि आलक्ष्य निर्णयार्थं समयसीमा निर्धारणप्रकरणे प्रेसिडेन्शियल रेफरेन्स् इत्येतस्मिन् विषये शीर्षन्यायालये अद्य समाचरितं स्यात् वादश्रवणम्। केन्द्र-राज्यप्रशासनयोः प्रत्युत्तरानुगुणं प्रकरणं श्रुतं स्यात्। तावत् गतदिने केरलप्रशासनेन अपि कृतः रेफरेन्स् इत्येतस्य विरोधः। सोनिया राहुल गान्धिभ्यां नेशनल हेराल्ड इत्याख्ये प्रकरणे समनिति प्रपत्रं प्रदत्तं स्यात् न वा? अद्य प्रकरणेन सम्बद्धे प्रवर्तननिदेशालयेन प्रकाशिते पत्रे संज्ञाननिर्णयप्रकरणे दिल्लीस्थितः न्यायालयः निजनिर्णयं श्रावयेत्। अन्ते तावत् संयुक्तराज्य अमेरिका चीन देशयोः मध्ये वाणिज्यिककरपरे सन्धिविषये अद्य पुनः समाचरितुं शक्नोति वार्ता। द्वयोः राष्ट्रपत्योः उपवेशनेन व्यापारगतः संघर्षः अल्पः स्यात् इति सम्भावना। इदानीं वार्ताः विस्तरेण। लोकसभायाम् अद्य अपि ऑपरेशन सिन्दूर इत्याख्ये विशेषाभियाने चर्चा निर्धारिता अस्ति। तावत् एतस्मिन् क्रमे प्रधानमन्त्री नरेन्द्र मोदी अद्य सायंकाले सम्बद्धायां चर्चायां भागं गृह्णीयात् इति अथ स्वकं वक्तव्यम् उपस्थापयेत्। तत्रैव केन्द्रीय गृहमन्त्री अमितशाहः अद्य मध्याह्ने 12 चर्चायाः समारम्भं कुर्यात्। अपरत्र कांग्रेस दलपक्षतः नेतृप्रतिपक्षः राहुल गान्धी अपि स्ववक्तव्यं प्रकाशयेत्। प्रियंका गान्धी, केसी वेणुगोपालः चापि अद्य कांग्रेस दलीयानां नेतॄणां वक्तृसूच्यां सम्मिलिते स्तः। अत्र क्रमे समाजवादी पार्टीति दलस्य अखिलेश यादवः अपि चर्चायां भवेत् सम्मिलितः इति सम्भाव्यते। इतः पूर्वं गतदिने लोकसभायां प्रायशः 11 होरावधिकी चर्चा जाता। सदनस्य कार्याचरणं मध्याह्ने 5:02 समारभ्य अर्धरात्रिं यावत् प्रायशः 1 यावत् प्रचलितम्। तावत् यदि राज्यसभायाः वार्तां कुर्मः तर्हि एतस्मिन् उच्चसदने अपि सिन्दूराभियाने मध्याह्ने 2 चर्चा समारभेत। रक्षामन्त्री राजनाथ सिंहः अस्याः चर्चायाः आरम्भं कुर्यात्। प्रशासनपक्षतः केन्द्रीय मन्त्री जेपी नड्डा इत्येषः अथ निर्मला सीतारमण इत्यसौ मुख्यवक्तृत्वेन सम्मिलितौ भवेताम्। राज्यसभायां नेतृप्रतिपक्षः मल्लिकार्जुन खड़गे इत्येषः विपक्षिदलस्य प्रथमः प्रवक्ता भवेत्। तावत् गतदिने लोकसभायाः कार्याचरणं 2 स्थगितं जातं। ततः परं समारब्धे कार्यजाते लोकसभायाम् ऑपरेशन सिन्दूर इत्येतत् विशेषाभियानमालक्ष्य 16 होरात्मिकी चर्चा समाचरिता। रक्षामन्त्री राजनाथ सिंहः चर्चायाः समारम्भं कृतवान् अथ ऑपरेशन सिन्दूर इत्येतस्मिन् विशेषाभियानविषये सूचनां प्रकाशितवान्। अत्रान्तरे सर्वप्रथमं रक्षामन्त्री विशिष्टे अभियाने सम्मिलितेभ्यः सैन्यवीरेभ्यः नमनाञ्जलिं प्रस्तुतवान्। ऑपरेशन सिन्दूर इत्येतस्मिन् विशेषाभियानविषये रक्षामन्त्री कथितवान् यत् भारतीयसेनया कोरतः कृते आक्रमणे पाकिस्तानस्य 9 आतङ्किप्रशिक्षणकेन्द्राणि ध्वंसितानि। एतस्मिन् सैन्याभियाने अनुमानानुसारं प्रायः भूयोपि 100 आतङ्कवादिनः, तेषां प्रशिक्षकाः अथ तदीयसहयोगिनः व्यापादितं गताः। हमारी सेनाओं द्वारा की गई वेल कोऑर्डिनेटेड स्ट्राइक्स ने 9 टेररिस्ट इंफ्रास्ट्रक्चर टारगेट्स को प्रिसीजन के साथ, सटीकता के साथ हिट किया।
और इस सैन्य कार्रवाई में एक अनुमान के अनुसार 100 से अधिक आतंकवादी, मैं बहुत संभल कर बोल रहा हूं अध्यक्ष महोदय, हमारी फिगर गलत ना होने पाए, फिगर इससे बहुत अधिक है, 100 से अधिक आतंकवादी, उनके ट्रेनर, उनके प्रशिक्षक, उनके हैंडलर, लश्कर-ए-तोयबा और हिजबुल मुजाहिदीन जैसे आतंकवादी संगठनों से संबंधित थे। ये वही आतंकी संगठन हैं जिन्होंने पाकिस्तान की सेना और ISI का जिन्हें खुला समर्थन प्राप्त है। अध्यक्ष तावत् रक्षामंत्री एतदपि सूचितवान् यत् मे मासस्य 10 दिनाङ्के रात्रौ प्रायः 1:30 पाकिस्तानेन भारतम् आलक्ष्य कृते आक्रमणे ड्रोन् यन्त्रस्य परमाणुयन्त्रस्य च प्रयोगः कृतः। पाकिस्तानेन कृतस्य एतस्य आक्रमण प्रत्युत्तरे भारतीयसेनायाः कार्याचरणं प्रभावयुतम् आसीत्। ऑपरेशन सिंदूर ट्राई सर्विसेज कोऑर्डिनेशन का एक बेमिसाल उदाहरण था। जब भारतीय वायुसेना ने आसमान से हमले किए, हमारी थल सेना ने जमीन पर मोर्चा संभाल लिया। हमारे जवान नियंत्रण रेखा पर पूरी ताकत से डटे रहे और पाकिस्तान की हर हरकत का करारा जवाब दिया। तत्रैव लोकसभायाम् ऑपरेशन सिंदूर इत्याख्ये प्रकरणे चर्चावधौ गतदिने भाजपा इत्येतस्य दलस्य सांसदः अनुराग ठाकुरः कांग्रेस दलम् अथ राहुल गान्धिमालक्ष्य कठोरं प्रहारं कृतवान्। अत्रान्तरे अनुराग ठाकुरः कथितवान् यत् देशम् आलक्ष्य कांग्रेस दलस्य राहुल गान्धेः च मिथ्या विचारः देशवासिभिः अवलोकितः। एलओपी लीडर ऑफ ऑपोजिशन से एलओपी लीडर अपोजिंग भारत बन गए हैं। उनके एजेंडे पे केवल भारत का विरोध है, भारतीय सेना का विरोध है और भारत के प्रधानमंत्री का विरोध करना ही लिखा है। पाकिस्तान और पाकिस्तान सरकार लश्कर-ए-राहुल के बयानों को अपने पक्ष में इस्तेमाल कर रही है और यही नहीं, पाकिस्तान सेना के प्रोपेगेंडा वीडियो में कांग्रेस पार्टी के राष्ट्रीय अध्यक्ष उनके बयान को लेकर पूरी दुनिया भर में दिखाया जा रहा है। मुझे पहले लगता था इनको दिक्कत मोदी जी से है, लेकिन अब मुझे पूर्ण विश्वास है इनकी दिक्कत मातृभूमि से भी है। भारतस्य प्रसिद्धा शत्रुञ्जय क्रीडिका दिव्या देशमुखः ऐषमः महिला चेस वर्ल्ड कप इत्येताभ्यां प्रतियोगिताभ्यां विजितवती। 19-वर्षीया दिव्या देशमुखः जॉर्जिया देशे समायोजितायां फिडे विश्वचषक प्रतियोगितायां भारतस्य एव दिग्गजक्रीडिकां कोनेरू हम्पी इत्येतां पराजित्य एतत् पदकं स्वायत्तीकृतवती। एतेन सहैव दिव्या देशमुखः विश्वचषक विजेत्री प्रथमा भारतीय महिला शतृञ्जय क्रीडिका संवृत्ता। ध्येयं यत् गतवर्षे एव दिव्या कनिष्ठवर्गीयां विश्वचषक प्रतियोगितायामपि विजयं प्राप्तवती आसीत्। दिव्या देशमुखस्य एतम् ऐतिहासिकं विजयम् आलक्ष्य राष्ट्रपतिपदासीना द्रौपदी मुर्मुः तस्यै शुभकामनाः प्रदत्तवती। सममेव एतस्यां प्रतियोगितायाम् उपविजेत्र्यै भारतस्य एव कोनेरू हम्पी इत्येतस्यै अपि तदीयभद्रप्रदर्शनार्थं शुभकामनाः राष्ट्रपतिवर्या प्रदत्तवती। राष्ट्रपतिवर्या एक्स इत्यत्र लिखितवती यत् दिव्या देशमुखाय मदीयाः हार्दिक्यः शुभकामनाः। या हि खलु फिडे इत्येतस्यां महिला विश्वचषक प्रतियोगितायां प्रथमा भारतीय महिला विजेत्री संवृत्ता। तदपि केवलं 19 एव। कोनेरू हम्पी इत्येषा उपविजेत्री अवर्तत। फिडे इत्येतस्याः महिला विश्वचषक प्रतियोगितायाः निर्णायकचक्रे क्रीडिका द्वयमपि भारतात् एव। एतत् अस्माकं देशे विशेषतः महिलासु समेधमानां प्रतिभां प्रदर्शयति। अहं सविश्वासं कथयामि यत् एतत् महिला द्वयमपि इतोपि गौरवं प्राप्स्यति, अस्माकं यूनः च प्रेरयिष्यति। तावत् फिडे महिला विश्वचषक प्रतियोगितायां भारतस्य दिव्या देशमुखः इतिहासं रचितवती। एतत् आलक्ष्य प्रधानमन्त्री नरेन्द्र मोदी अपि तस्यै शुभकामनाः प्रदत्तवान्। सममेव प्रधानमन्त्री उपविजेत्र्याः कोनेरू हम्पी इत्येतस्याः भद्रं खेलकौशलम् आलक्ष्य तस्यै अपि शुभकामनाः प्रदत्तवान्। प्रधानमन्त्री एक्स इत्यत्र सामाजिके सञ्जालपटले लिखितवान् यत् उत्कृष्टस्य भारतीय शत्रुञ्जय क्रीडिकाद्वयस्य ऐतिहासिकी निर्णायक स्पर्धा।
दिव्यादेशमुखस्य फिडे इत्येतस्यां महिला विश्वशत्रुञ्जय प्रतियोगितायां विजेतृत्वम् आलक्ष्य गर्वम् अनुभवामि। एताम् उल्लेखनीयोपलब्धिमालक्ष्य तस्यै वर्धापनानि, या हि खलु युवभ्यः प्रेरयिष्यति। कोनेरू हम्पी इत्येतया अपि एतस्यां प्रतियोगितायाम् अद्भुतं कौशलं प्रदर्शितवती। क्रीडिकाभिः तदीयेभ्यः भविष्यगतेभ्यः प्रयासेभ्यः शुभकामनाः। विधेयकानि आलक्ष्य निर्णयार्थं समयसीमा निर्धारणप्रकरणे प्रेसिडेन्शियल् रेफरेन्स् इत्येतस्मिन् विषये अद्य शीर्षन्यायालये वादश्रवणं समाचरितं स्यात्। अत्रान्तरे केन्द्र-राज्यप्रशासनयोः प्रत्युत्तरानुगुणं प्रकरणं श्रुतं स्यात्। तावत् गतदिने केरलप्रशासनेन अपि रेफरेन्स् इत्येतस्य विरोधः कृतः आसीत्। एतद्धि प्रकरणं सर्वोच्चन्यायालयस्य एप्रिल् मासस्य 8 दिनाङ्कस्य प्रसङ्गेन सह सम्बद्धमस्ति, यस्मिन् शीर्षन्यायालयेन संविधानस्य निर्धारितानुच्छेदानुगुणं पुरस्कृत्य राष्ट्रपति-राज्यपालाभ्यां विधेयकपारितस्य समयसीमा निर्धारिता आसीत्। राष्ट्रियशिक्षानीतेः 2020 इत्यस्याः अद्य 5 वर्षाणि प्रपूरितं गतानि। एतस्मिन् अवसरे अद्य नवदिल्लीस्थिते भारतमण्डपम् इत्यत्र अखिलभारतीयशिक्षासमागमस्य आयोजनं समाचरितं स्यात्। एतस्मिन् आयोजने केन्द्रीयशिक्षामन्त्री धर्मेन्द्रप्रधानः, राज्यमन्त्री जयन्तचौधरी इत्येषः अथ डॉ सुकान्त मजूमदारः उपस्थिताः भवेयुः। शिक्षासमागमाख्ये एतस्मिन् कार्यक्रमे शिक्षानीतेः प्रावधानानुसारम् अनेकेषां नवोपक्रमाणां समारम्भः स्यात्। अवधेयं यत् 2020 वर्षे जुलै मासस्य 29 दिनाङ्के प्रशासनेन राष्ट्रियशिक्षानीतिः अभिस्वीकृता आसीत्। सोनिया राहुल गान्धिभ्यां नेशनल हेराल्ड इत्याख्ये प्रकरणे समन इति प्रपत्रं प्रदत्तं स्यात् न वा, अद्य एतस्मिन् प्रकरणेन सम्बद्धे प्रवर्तननिदेशालयेन प्रकाशिते पत्रे संज्ञाननिर्णयप्रकरणे दिल्लीस्थितः न्यायालयः निजनिर्णयं श्रावयेत् इत्यवधेयम्। विदेशवार्तायां संयुक्तराज्यामेरिका चीन देशयोः मध्ये वाणिज्यिककरपरे सन्धिविषये अद्य पुनः वार्ता समाचरितुं शक्नोति। द्वयोः राष्ट्रपत्योः उपवेशनेन एतेन व्यापारगतः संघर्षः अल्पः स्यात् इति संभावना अस्ति। उत्तरप्रदेशस्य मुख्यमन्त्रिणः योगी आदित्यनाथस्य उपस्थित्यां काशी विश्वनाथ ज्योतिर्लिङ्गस्य अथ श्रीरामेश्वर ज्योतिर्लिङ्गस्य च मध्ये पवित्रजलस्य पारस्परिकस्य आदानप्रदानस्य पवित्रानुष्ठानं जातम्। तावत् शुभकार्ये एतस्मिन् श्रीकाशी विश्वनाथ धाम्नः प्रेषितेन अभिषिक्तेन जलेन रामेश्वरं ज्योतिर्लिङ्गस्य प्रधानमहादेवस्य श्रीरामनाथ स्वामी भगवतः श्रावणमासे अभिषेकपूजनं समाचरेत्। तत्रैव रामेश्वरं स्थलात् प्रेषितेन पवित्रजलेन श्रावणमासस्य पूर्णिमातिथौ श्री विश्वेश्वर ज्योतिर्लिङ्गस्य जलाभिषेकं भवेत् इति। अयं हि निश्चप्रचम् उत्तरभारत दक्षिणभारतयोः त्रयाणां महत्त्वपूर्णतीर्थस्थलानां काशी प्रयागराज रामेश्वर स्थलानां मध्ये आध्यात्मिकैकतायाः संवर्धनदिशि एकः अभिनवः प्रयासः अस्ति। भगवते शिवाय नागदेवतायै च समर्पितं नागपञ्चम्याः शुभपर्व अद्य निखिले हि देशे आमानयति। ध्येयं यत् श्रावणमासस्य शुक्लपक्षस्य पञ्चमी तिथौ नागपञ्चमीति विशेषपर्व आमान्यते। शुभावसरे तस्मिन् उज्जैननगर्याः नागचन्द्रेश्वर मन्दिरं शिवभक्तेभ्यः श्रद्धालुभ्यः च उद्घाटितं भवेत्। महाकालेश्वर मन्दिर परिसरस्य उच्चभवने स्थितम् इदं हि मन्दिरं प्रतिवर्षं केवलम् एकस्मिन् दिने एव अर्थात् नागपञ्चम्याः शुभपर्वणि उद्घाट्यते। नागपञ्चम्याः पर्वणि एतस्मिन् मन्दिरे विशिष्टरूपेण पूजार्चना क्रियते, तदनु मन्दिरस्य कपाटं पिहितं भवति इति। अधुना एतेन सहैव वार्तासंस्करणमेतत् सम्पद्यते। अभिनववार्ताभिः सह पुनः उपस्थास्यामः। तावत् शुभं भूयात्।